गोविन्द गोविन्द गोविन्दः। श्रीमद्भगवता महापुरुषस्य श्रीविष्णोराज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलौ युगे प्रथमे पादे अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणदिग्भागे श्रीरङ्गस्योत्तरप्रदेशे गङ्गाकावेर्योर्मध्यप्रदेशे शोभनस्थले समस्त देवता भगवद्भागवताचार्य अस्य श्रीसन्निधौ जक्केनहळ्ळि श्रीक्षेत्र श्री अहोबल लक्ष्मीनारसिंहस्वामिनः श्रीक्षेत्र दिव्यसन्निधौ अस्मिन् वर्तमाने व्यवहारके चान्द्रमानेन अस्य प्रभवादि षष्टि संवत्सराणां मध्ये श्रीमते पराभवनाम संवत्सरे उत्तरायणे वैशाखमासे शुक्लपक्षे चतुर्दश्यां शुभतिथौ चित्तानक्षत्र उपरि स्वातिनक्षत्रयुक्तायां बृहस्पतिवासरयुक्तायाम् अस्यां शुभतिथौ अस्मिन् दिने शुभयोग शुभकर्ण एवं गुण विशेषेण विशिष्टायाम् अस्यां शुभतिथौ अस्मिन् दिने करिष्यमाणः वर्षे वर्षे कर्तव्या एतद्वर्ष प्रयुक्ताङ्गत्वेन श्री नरसिंहजयन्ती प्रयुक्ताङ्गत्वेन समस्त आस्तिकभक्तमहाजनानां क्षेम स्थैर्य धैर्य अभय आनंद दीर्घायुष्य आरोग्य सकलैश्वर्यादीनाम् उत्तरोत्तर अभिवृद्धिपूर्वका अस्य यजमानस्य भारद्वाजगोत्रोद्भवायाः पूर्वाषाढनक्षत्रे धनुस्सुराशो जातायाः सुदर्शन बीवैना शर्मणः मानसा नाम्न्याः उत्तरफल्गुणी नक्षत्रो जातायाः श्रद्धा नाम्न्याः हस्तानक्षत्रे कन्याराशो जातायाः मेधा नाम्न्याः पुष्यानक्षत्रे कर्काटकराशो जातायाः नीलग्रीवा शर्मणः स्वातिनक्षत्रे तुलाराशो जातायाः कश्यपगोत्रोद्भवस्य।